सर्वम् अग्निं काण्डस्थानीतो जलोपकार पवित्रासनं धारयामि। श्री वैष्णव सम्प्रदाय प्रकारेण अद्येः श्री चण्डिका परमेश्वरी देवी उपासना होमाख्यं मध्ये करिष्ये। दुर्गाष्टमी प्रीतिकालस्थानेषु सर्वोपचारार्थे नमो नमः। नमो नमः। आसनादि उपचारार्थे दर्भासनं समर्पयामि। प्रथमवारे श्री चण्डिका होम सहित महालक्ष्मी होम सहित विद्यापीठेश्वरीं श्री सरस्वती होमाख्यं करिष्ये। संकल्पित प्रकारेण देवी उपासन होमाख्यं करिष्ये। अदिते अनुमन्यस्व, अनुमते अनुमन्यस्व, सरस्वते अनुमन्यस्व, अग्निं देवसवित प्रसुव, अग्नये नमो नमः।